कामिनी धर्मद्रवे विख्याते पापं मे हर जाह्नवी। भगवते श्रीगङ्गादेव्यै नमः। सप्तसागरेभ्यो नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। नमस्कारकान् समर्पयामि। अथ सूर्यार्घ्यः, सूर्य भगवान को अर्घ्य देंगे। एहि सूर्य सहस्रांशो तेजोरासे जगत्पदे अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। श्री सूर्यनारायणाय नमः। ध्यानं ध्यानार्थे अर्घ्यं समर्पयामि। प्रार्थनापूर्वकं नमस्कारकान् समर्पयामि। हस्ते अक्षतपुष्पाणि गृहीत्वा स्वस्ति वाचनं कृत्वा हरिः ओं स्वस्ति न इन्द्रो वृद्धशरवाः स्वस्ति नः विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातो बृहर्षवा मरुतः वृष्णिमातरः शुभञ्जावानो विदधे गोजगमायाः अग्निर्वामनवः सोरक्षसो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभृजत्राः स्थिरैरङ्गैस्तुष्टुवागुंस्तनो भृभ्यशेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवाजतरार्षकराजरसन्दनो नाम पुतरासोऽत्र पितरो भवन्ति मानो मदीयारीरिखदायुर्गन्धोः हरिद्रद्यौररितिरन्तर्क्षमरितिर्माता सविता सपुत्राः विश्वे देवा अदितिः पञ्चजना हरिद्रजातमरिद्रजनितमम्म द्यौः शान्तिरन्तर्क्षको शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु। शन्नः गोर्वराजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतो श्रीमन्महागणाधिपतये नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि गृहीत्वा गौरी गणपति में चढ़ा दीजिए। बाएं हाथ में पीली चावल रख करके दाहिने हाथ से नमः शब्द के उच्चारण में चढ़ाते जाइएगा। ओम श्रीमन् महागणाधिपतये नमः। लक्ष्मी नारायणाभ्याम नमः। उमा महेश्वराभ्याम नमः। वाणी हिरण्यगर्भाभ्याम नमः। सुजीवनन्दराभ्याम नमः। माता पितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। स्थान देवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। एतत् कर्मधान देवताभ्यो नमः। हस्ते अक्षतपुष्पाणि गृहीत्वा अथ गणेश स्मरणं कृत्वा सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् षड्यादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटश्चैव विघ्नस्तस्य न जायते। शुक्लां वरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नो प्रशान्तये। अभीप्सिताथ सिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नादितेषाममङ्गलम् एषां हृदयस्थो भगवान् मङ्गलायतनं हरि। तदेव लग्नं सुदिनं तदेव विद्याबलं नैव बलं तदेव तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं नैव बलं तदेव लक्ष्मीपदे देङ्घ्रियुगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः। येषां इन्दीवरस्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः। तत्र शीर्विजयोर्भूतिर्ध्रुवा नीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जनः पर्युपासते तेषां नित्यां ह्योक्तानां योगक्षेयं महाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नृत्यं व्रजामि शरणं हरिं। सर्वेश्वरामहं कार्येषु त्रयस्त्रिभुवनेश्वरः। देवादिशन्तु न सिद्धिं ब्रह्मेशान जनार्दन। विश्वेशं माधवं दण्ड्यं दण्डपाणिं च भैरवं। वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकां। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा। निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानं ब्रह्मा विष्णु महेश्वर। सरस्वती प्रणम्यादौ सर्वकामार्थसिद्ध्यये धर्मकामार्थसिद्ध्यये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। नमस्कारकान् समर्पयामि। हस्ते सङ्कल्पपात्रं गृहीत्वा अरसङ्कल्पः। त्रयवाराः विष्णुनामुच्चारणं गुरो। तिथे विष्णुस्तथा वारो नक्षत्रं विष्णुरेव च। योगश्चाकरणं चैव सर्वं विष्णुं मयं जगदा। ॐ विष्णवे नमः। ॐ विष्णवे नमः। ॐ विष्णवे नमः। ॐ विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमानस्याद्यशे ब्राह्मणोऽन्येतद्यपरार्धे शेषेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे प्रथमचरणे बौद्धावतारे भूर्लोके जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्तैकदेशान्तर्गता भारतदेशे भारतदेशान्तर्गता छत्तीसगढप्रदेशे छत्तीसगढप्रदेशान्तर्गता महासमुन्द्जिला अन्तर्गते सरैपाली ग्रामे भगवान् शिव सम्मुखे सिद्धार्थनामाब्दे संवत्सरे मासानां मासोत्तमे मासे ज्येष्ठमासे शुभे शुक्ले पक्षे शुक्लपक्षीया अद्य नवम्यां शोभन्यधौ बुधवासरान्वितायामुत्तराफाल्गुनक्षत्रे वज्रयने प्रवर्धमाने योगे कन्याराशिते चन्द्रे सुराशिते श्री सूर्ये सूर्य उत्तरायणे ग्रीष्म ऋतौ अमुग्गोत्रः विराट् गोत्रः अमुग्नाम्ने धेयजमानस्य सरिता नाम्ने धेयजमानस्य तस्य पुत्र मनीष नाम्ने धेयजमानस्य तस्य प्रतिनिधि भूतस्वरूपेण अद्य वामुग्गोत्रस्य भारद्वाज गोत्रस्य अमुग्नाम्ने धेयजमानस्य सुलीन नाम्ने धेयजमानस्य तस्य भार्या लक्ष्मीस्वरूपिणी श्रीमती वीणा नाम्ने धेयजमानस्य अद्य वा अमुग्गोत्रस्य गर्गगोत्रस्य अमुग्नाम्ने धेयजमानस्य श्री सुनील नाम्ने धेयजमानस्य तस्य भार्या लक्ष्मीस्वरूपिणी श्रीमती सविता नाम्ने धेयजमानस्य अद्य वा अमुग्गोत्रस्य कश्यप गोत्रस्य अमुग्नाम्ने धेयजमानस्य विनोद नाम्ने धेयजमानस्य तस्य भार्या लक्ष्मीस्वरूपिणी श्रीमती रानु नाम्ने धेयजमानस्य बुलेगा सह कुटुम्बस्य सपरिवारस्य मम इह जन्म जन्मान्तरे बाल्य प्रौगण्य युवा वृद्ध कालेषु माता पिता गुरु ब्राह्मण तिरस्कार गर्भहत्या बालहत्या नाना पातक उत्पातकानां ज्ञात अज्ञात पाप भक्ष्य अभक्ष्य भोजन दोष प्रायश्चिते दैहिक दैविक भवतिक त्रयताप शान्तये प्रथम चतुर्थ अष्टम एकादश स्थानेषु क्रूरग्रह निवाराय शान्तये भूत प्रेत डाकिनो शाकिनी योगिनी मशानी कुष्मांड क्षेत्रपाल पूतना भैरवादि गणदोष शान्तये मनसा वाचा काया कृत्य सांसर्गीय। पाप प्रायश्चिते श्री कृष्णचंद्र देव प्रीतिद्वारा सर्व पाप क्षयपूर्वक दीर्घायो विपुल धनधान्य पुत्रपौत्रादि संतति अभिवृद्धि प्राप्त्यर्थम अप्राप्तलक्ष्मी प्राप्त्यर्थम प्राप्तलक्ष्मी चिरकाले सन रक्षणार्थम मनोभिलषित कामना संसिद्ध्यर्थम। आपके मन में जो भी कामना होगा उसका स्मरण कर लेंगे। बोलेगा सदा अभिष्ट कामना सिद्ध्यर्थम यथा संहित आवाहित देवता यथा गौरी गणपति वरुण आदि दीप देवता संहित आदित्यादि नवग्रह मंडल देवता अधिदेवता प्रत्याधिदेवता गणेशादि पंचलोकपाल इंद्रियादि दस दिक्पाल देवता प्रसन्नता सिद्ध्यर्थम अजरादि क्षेत्रपाल देवता सहित श्री हनुमत देवता श्री रामचंद्र देवता श्री षोडश मातृका देवी श्री चतुष्षष्ठी योगिनी देवी श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्म देवी सहित श्री सहित सप्त घृत मातृका देवी ब्रह्मादि द्वारपाल भैरव देवता सहित श्री ब्रह्मादि सर्वतोभद्र मंडल देवता श्री लक्ष्मी नारायण देवता अखंड ज्योति तुलसी देवी सहित श्री व्यास नारायण श्री लक्ष्मी नारायण देवता श्री श्याम सदाशिव देवता यथा लब्धोपचारैः यथा ज्ञानेन यथा श्रद्धा अनुसारेण श्रीमद् भागवत महापुराण अंतर्गते पंचम दिवसे प्रातःकालीन मांगलिक पूजनं तथा च विशेषतः स्वर्गीय श्री कोयल नाम्नी प्रेति तस्य वैकुंठ प्राप्ति हेतवे श्रीमद् भागवत महापुराण सप्ताह ज्ञान यज्ञ श्रवणं मूल पाठ सहित श्री गायत्री मंत्र जप निमित्तर्थे संकल्पं महं करिष्ये कारयिष्ये च। ॐ मा जाग्रदो दूरमुदैति दैवन्तरो सप्तस्यदधैवैति दूरङ्गमञ्ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु शिवसङ्कल्पमस्तु सङ्कल्पसिद्धिरस्तु। तत्रादौ निर्विघ्नता संसिद्ध्यर्थं श्रीगणेशम्बिकयोः स्मरणं चाहं करिष्ये कारयिष्ये च। गौरी गणपति का ध्यान करेंगे। हरि ओम मा गणानान्त्वा गणपतिगो हवामहे प्रियानान्त्वा प्रियपतिगो हवामहे निधीनान्त्वा निधिपतिगो हवामहे वसो मम आहमजानि गर्भदं अंबिकें बालिके नमानयति कश्चन सस्वगः सुभद्रिकां काम्बीलवासिनीं श्री गणेशम्बिकाभ्यां नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। नमस्कारकान् समर्पयामि। अथ वरुण देवता ध्यानम्। ॐ मा तत्वाजा ब्रह्मणा बन्धमानस्तदा शास्ते जजमानो हविर्भिः अहेडमानो वरुणे हवोद्युरुशको शमान आयुः प्रमुखीः। कला कला हि देवानां दानवानां कला कला संग्रह्य निर्मितो यस्मात् कलशस्तेन कथ्यते। पूर्वे ऋग्वेदाय नमः, दक्षिणे यजुर्वेदाय नमः, पश्चिमे सामवेदाय नमः, उत्तरे अथर्ववेदाय नमः, मध्ये अपाम्पदये बं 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 वरुणाय नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। नमस्कारकान् समर्पयामि। कलश के पास चढ़ा दीजिए। अथ दीपदेवता ध्यानम्। भो दीपदेवरूपस्त्वं कर्मसाक्ष्यमिता यावत् कर्म समाप्तिः स्यात् तावत् त्वं स्वस्तिरो भव। ज्वालामालिन्यै नमः, रत्नेश्वर्यै नमः। सर्वोपचारार्थे अक्षत्पुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। आसनार्थे पुष्पाणि समर्पयामि। आसन के लिए पुष्प चढ़ा दीजिए। अथ पूजन प्रारंभः। जल। ओम मा देवस्य वासविदुः प्रशवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां मा पाद्योः पाद्यं हस्तयोः अर्घ्यं मुखे आत्मन्यं स्नानमात्मन्यं जलं समर्पयामि। तत्परान्ते पञ्चामृतस्नानम्। ओम मा पञ्चानद्याः सरस्वतीमभियन्ते स्रोतसः सरस्वती तु पञ्चधाशो देशे भवसरिता। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धजलस्नानं गङ्गाजलस्नानं समर्पयामि। तदुपरान्ते गन्धोदकस्नानम्। अग्गोषुनाते अग्गोषुः पृच्छ्यतां परुखा परुः गन्धस्ते शो मम वधु मदाय रसो अच्युतः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते आत्मनीयं जलं समर्पयामि। तदुपरान्ते वस्त्रम् उपवस्त्रं रक्षासूत्रम् उपास्मै गायतान्नरः पवमाना इन्दवे अभिदेवां इयक्षते। वस्त्रम् उपवस्त्रं रक्षासूत्रं समर्पयामि। वस्त्रान्ते आचमनीयं जलं समर्पयामि। तदुपरान्ते यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सहजं पुरस्तात् आयुष्यमग्रमजशुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। तदुपरान्ते चन्दनानुलेपनं गन्धद्वारां दुरादर्शां नित्यपुष्टां करेषिणीमीश्वरीं सर्वभूतानां तामिहोपवैषियं चन्दनानुलेपनं समर्पयामि। तदुपरान्ते अक्षत्पुष्पाणि दुर्वाङ्कुराञ्च अक्षताश्च सुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाणा परमेश्वरा माल्यादेन सुगन्धेन मालित्यादिनि वै प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यतां दुर्वाङ्कुरा संमितान् मङ्गलप्रदान् आनितास्तव पूजार्थं गृहाणा गणनायका। अक्षत्पुष्पाणि समर्पयामि। दुर्वाङ्कुरान् समर्पयामि। शमिपत्रं जतो यतः समीहसे ततो नो अभयं गुरो शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः। शमिपत्रं समर्पयामि। तदुपरान्ते बिल्वपत्रं त्रिजलं त्रिगुणाकारं त्रिनेत्रं चादधायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणं बिल्वपत्रं समर्पयामि। तदुपरान्ते नानापरिमलद्रव्याणि ॐ माहिरिव भोगैः पर्जेति बाहुं जायाहेतिं परिबाधमानः हस्तघ्नोऽभिषवायुनान्विदवान् भूमान् भूमाग्गोसं परिबाधविश्वतः। नानापरिमलद्रव्याणि समर्पयामि। तदुपरान्ते सुगन्धित इत्रमित्रफुल्लेलम् ॐ मा त्र्यम्बकं यजामहे सुगन्धिं श्रीवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। सुगन्धितित्रमित्रफुल्लेलं समर्पयामि। तदुपरान्ते नैवेद्यं पुरतो निधाय धूपम्। तदुपरान्ते प्रत्यक्षधूपं दीपं दर्शयामि। हरिः ओं मा ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरुदशद्वैश्यः पद्भ्यागोशूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वाश्च प्राणश्च मुखादग्निरजायत। प्रत्यक्षधूपं दीपं दर्शयामि। दीपान्ते आत्मनीयं जलं समर्पयामि। हस्तौ प्रक्षाल्य गोविन्दाय नमो नमः। तदुपरान्ते नैवेद्यस्पर्शनं कुर्यात्। त्वदीयं वस्तु गोविन्दा तुभ्यमेव समर्पये गृहाण सुमुखो भूत्वा प्रसीदा परमेश्वर। नैवेद्यं निवेदयामि। सफलतामुल्पेटिकायां समर्पयामि। सर्वोपरि पंच आचमन्यं जलं समर्पयामि। 5 बार जल घुमा दीजिए। प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पाणिमुद्रापोषणं हस्तप्रक्षालनं मुखप्रक्षालनम् इति आचमन्यं जलं समर्पयामि। तदुपरान्ते अखण्डऋतफलम्। जाः फलिनीर्जाः फलाः अवगपाजाशवगपिणीः बृहस्पतिरसोतास्तानो मुञ्चन्वग्गोहसः अखण्डऋतफलं समर्पयामि। ऋतफलान्ते आत्मनीयं जलं समर्पयामि। तदुपरान्ते करोद्वर्तनं चन्दनानुलेपनम्। सिञ्चन्ति परिखिञ्चन्त्युत्सिञ्चन्ति पुनन्ति चाशुरायैव भ्रेमदे किन्द्वो परदे किन्द्वः करोद्वर्तनं चन्दनानुलेपनं समर्पयामि। तदुपरान्ते द्रव्यदक्षिणां यद्दत्तं यत्परादानं यद्वोर्तं जाश दक्षिणाः तदग्निर्वैश्वकर्मणः स्वर्देवे खुनो दधत द्रव्यदक्षिणां समर्पयामि। सर्वोपरि आत्मनीयं जलं समर्पयामि। तदुपरान्ते कपूरारदक्यम्। ॐ मायिरग्गो हवे प्रजननं मे अस्तु दशवीरग्गो सर्वगणग्सुवस्ताये आत्मशानि प्रजा शनि पशु शनि लोक शन्यभय शनि अग्निः प्रजां बाहुलां मे करोत्वन्नं वयोरेतो अस्मासु दत्ता कपूरार्दिक्यं समर्पयामि। सर्वोपरि आत्मनीयं जलं समर्पयामि। हस्तौ प्रक्षाल्य गोविन्दाय नमो नमः। हस्ते अक्षतपुष्पाणि गृहीत्वा अथ मन्त्रपुष्पाञ्जलिः। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्ना देहनागं महिमानः सचन्द्र यत्र भूर्वेषाद्याः सन्ति देवाः। मन्त्रपुष्पाञ्जलिं समर्पयामि। तदुपरान्ते प्रदक्षिणां यानि कानि च पापानि जन्म जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रतीक्षाणां पदे पदे प्रदक्षिणां समर्पयामि। तदुपरान्ते विशेषार्घ्यः। एक पात्र में फल, फूल, दुबी, चंदन, पीला चावल, जल और द्रव्य रख लीजिए। पीले चावल, फूल, दुबी, द्रव्य, चंदन, जल। रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षक भक्तानामभयं कर्ता तात्र भव भवार्णवात् द्वै मातृकृपा सिन्धो श्यामा प्रभो वरदस्त्वं वरं देहि वाञ्छितं वाञ्छितार्थका। मुलेगा अनेन सफल अर्घेणा वरदो अस्तु फलदो अस्तु सदा मम श्री विघ्नराजाय नमः। विशेषार्घ्यं समर्पयामि। नमस्कारकान् समर्पयामि। हस्ते अक्षतपुष्पाणि गृहीत्वा प्रार्थयेता विघ्नेश्वराय वरदाय शूरप्रियाय लम्बोदराय शकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। त्वं वैष्णवे शक्तिररन्दवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना विमुक्तिहेतुः। नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय सुपाशहस्ताय जसासनाय जलाधिनाथाय नमो नमस्ते। जलाधिनाथाय नमो नमस्ते। जले ज्वाला स्थले ज्वाला ज्वाला पर्वतमस्तके त्रैलोक्यव्यापिनी ज्वाला ज्वाला देवी नमोऽस्तु ते। प्रार्थनापूर्वकं नमस्कारकान् समर्पयामि। अक्षतपुष्पाणि समर्पयामि। बोले विघ्नहर्ता गणेश जी महाराज देवता की जय। हस्ते अक्षतपुष्पाणि गृहीत्वा अथ षोडशमातृका देवी ध्यानम्। ॐ गौरी पद्मा सची मेधा सावित्री विजया जया देवसेना स्वधा स्वाहा मातरो लोकमातरः ददे पुष्टे तथा तुष्टेरात्मना कुलदेवता गणेशेनाधिकारेदौ वृद्धौ पूज्याश्च षोडश। श्री षोडशमातृका देव्यै नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। अथ चतुष्षष्ठि योगिनी देवी ध्यानम्। आवाहयामि देवीर्योगिनी परमेश्वरी योगाभ्यासेन सन्तुष्टाः परमं ध्यानसमन्विताः दिव्यकुण्डलशङ्काशा दिव्याज्वालासिलोचना मूर्तिर्महर्तिमूर्ताश्च उग्राश्चैवोगरूपिणी अनेकभावसंयुक्ता अनेकास्तस्य धारिणी यज्ञे कुर्वन्तु निर्विघ्नं श्रेयो यच्छन्तु मातरः। ॐ चतुष्षष्ठि योगिनी देव्यै नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। अथ मा महाकालिका देवी ध्यानम्। ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुषण्डिं शिरः शङ्खं चन्दरदिं गिरेसेनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पादशकां सेवे महाकालिकां यामस्तोषविदे हरौ कमलजो हन्तुं मदं कैटभं। श्रीमहाकालिका देव्यै नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। अथ मा महालक्ष्मी देवी ध्यानम्। अक्षस्त्रक्परशं गदेषु कलशं बन्धं धनुष्कुण्डिकां दण्डं शक्तिमशिं चर्मजलजां घण्टां सुराभाजनं शूलं पाशशुदचते हस्ते प्रसन्नानां सेवेशैर्भिमर्दिनीमिह महालक्ष्मीं सरोजस्थितां श्रीमहालक्ष्मीदेव्यै नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। अथ श्रीमहासरस्वती देवी ध्यानम्। ॐ घण्टाशूलः शङ्खमुशरे चक्रं धनुश्चायकं हस्ताब्जै दधतीं धनान्तविलसच्छेतां शतल्यप्रभां गौरी देहसमुद्भवां दृगतामाधारभूतामः पूर्वामत्र सरस्वतीमनुभजे शुम्भाददैत्यार्दिनीम्। श्रीमहासरस्वतीदेव्यै नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। अथ श्री सप्तघृतमातृका देवी ध्यानम्। ॐ मा वसोः पवित्रमशिषतधारं वशोः पवित्रमशिसहस्रधारं मा देवस्त्वा सविता पुनातु वशोः पवित्रेण शतधारेण शुभवा कामदुःखः। श्री सप्तघृतमातृका देव्यै नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। अथ श्री अखंड ज्योति देवी ध्यानम्। ॐ अग्निर्ज्योतिर्खां ज्योतिर्खमार्खमो वर्चसा वर्चसवान्ना सहस्रदा असि सहस्रायत्वा ज्वालामालिन्यै नमः रत्नेश्वर्यै नमः। सर्वोपचारार्थे अक्षतपुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। अथ भगवती श्री तुलसीदेवी ध्यानं। जगद्दात्रे नमोस्तव्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्ट्यन्तकारिणः। नमस्तुलसे कल्याणी नमो विष्णो प्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्प्रदायिके। तुलसीपादमां नित्यं सर्वपदभ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम्। भगवते श्री तुलसीदेव्यै नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। अथ पूजन प्रारम्भः। आसनार्थे पुष्पाणि समर्पयामि। आसन के लिए पुष्प चढ़ा दीजिए। जल। ओम मा देवस्य वासविदुः प्रसवेश्विनोर्बाहुभ्यां पोष्णो हस्ताभ्यां मा पुष्कर। पाद्योः पाद्यं हस्तयोः अर्घ्यं मुखे आत्मनि विष्णानिमात्मन्यं जलं समर्पयामि। तत्परान्ते पञ्चामृतस्नानं पयोदधिकृतं चैव मधु च शर्करान्वितं पञ्चामृतं मया देवं स्नानार्थं प्रतिगृह्यताम्। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धजलस्नानं समर्पयामि। गङ्गाजलस्नानं समर्पयामि। तत्परान्ते गन्धोदकस्नानं मलयाचलसम्भूतं चन्दना गुरुमिश्रितं सलिलं देवदेवेशे शुद्धस्नानाय गृह्यताम्। विधीयतां। गन्धोदकस्नानं समर्पयामि। तदुपरान्ते शुद्धोदकस्नानं समर्पयामि। तदुपरान्ते वस्त्रम् उपवस्त्रं रक्षासूत्रं पद्मयुग्मं मया दत्तं कञ्चुकेन समन्वितं परिदेहि कृपां कृत्वा मातर्दुर्गार्तिनाशिनी। वस्त्रम् उपवस्त्रं रक्षासूत्रं समर्पयामि। वस्त्रान्ते आत्मनीयं जलं समर्पयामि। तदुपरान्ते चन्दनानुलेपनं गन्धद्वारां दुरादर्शां नित्यपुष्टां करेशनीमीश्वरीं सर्वभूतानां दामिहोपभयेष्यं चन्दनानुलेपनं समर्पयामि। तदुपरान्ते अक्षत्पुष्पाणि अक्षदाश्चासुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाणा परमेश्वरा माल्यादेनि सुगन्धेनि मालित्यादिनि वै प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। अक्षत्पुष्पाणि समर्पयामि। दुर्वाङ्कुरान् समर्पयामि। बिल्वपत्रं त्रिदलं त्रिगुणाकारं त्रिनेत्रं चादधायधं त्रिजन्म पापसंहारं बिल्वपत्रं शिवार्पणं। तदुपरान्ते शमिपत्रं जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः शमिपत्रं समर्पयामि। तदुपरान्ते नानापरिमलद्रव्याणि अहिरिव भोगैः पर्चेदिबाहुञ्जायाहेतिं परिबाधमानः हस्तग्नो विश्वावयुनानि विद्वान् पुमान् पुमागोसं परिपाद विश्वतः नानापरिमलद्रव्याणि समर्पयामि। तदुपरान्ते सुगन्धित इत्रमित्रफुल्लेलं त्र्यम्बकं यजामहे सुगन्धिं मुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमावृतात् सुगन्धित इत्रमित्रफुल्लेलं समर्पयामि। तदुपरान्ते नैवेद्यं पुरतो निधाय धूपम् ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरुतस्य वैश्यः पद्भ्याकुशोत्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुप्राणश्च मुखादग्निरजायत। प्रत्यक्षधूपं दीपं दर्शयामि। दीपान्ते आत्मनीयं जलं समर्पयामि। हस्तौ प्रक्षाल्य गोविन्दाय नमो नमः। तदुपरान्ते नैवेद्यस्पर्शनं कुर्यात्। ताद्वदीं वस्तु गोविन्द तुभ्यमेव समर्पये। गृहाणाशुमुखो भूत्वा प्रसीद परमेश्वरा। नैवेद्यं निवेदयामि। नैवेद्यान्ते पञ्च आचमन्यं जलं समर्पयामि। प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पाणिमुत्तरापोषणं हस्तप्रक्षालनं मुखप्रक्षालनमिति आचमन्यं जलं समर्पयामि। पंच आचमनी जल 5 बार जल घुमा दीजिए। हो गया। सबलताम्बुलपेटिकायां समर्पयामि। तदुपरान्ते अखण्डऋतफलम् इदं फलं मया देवं स्थापितं वृषस्तवादेन मे शफलरवाप्ते भवेत् जन्मनि जन्मनि। अखण्डऋतफलं समर्पयामि। ऋतफलान्ते आचमनीयं जलं समर्पयामि। तदुपरान्ते करोद्वर्तनं चन्दनानुलेपनम्। ॐ शिञ्जन्ते परिखिञ्जन्त्युत्सिञ्जन्ते पुनन्ति चाशुरायैव प्रेमदेकिन्त्वो परदेकिन्त्वः। करोद्वर्तनं चन्दनानुलेपनं समर्पयामि। तदुपरान्ते द्रव्यदक्षिणां दक्षिणाहेमसहिता यथाशक्ति समर्पिताम् अनन्तफलदामेन गृहाणा परमेश्वरी दक्षिणां समर्पयामि। सर्वोपरि आचमनीयं जलं समर्पयामि। तदुपरान्ते कपूरार्तिक्यम् आरार्त्रिपार्थे भग्नो राजः पितुर्ब्राहिधामभिदिवः सदा कोशे बृहते वेष्टसाद्वेखं वर्तते तमः। कपूरार्तिक्यं समर्पयामि। सर्वोपरि आचमनीयं जलं समर्पयामि। हस्तौ प्रक्षाल्य गोविन्दाय नमो नमस्ते। अक्षतपुष्पाणि गृहीत्वा अधमन्त्रपुष्पाञ्जलिः यज्ञेन यज्ञमय जन्त देवास्तानि धर्माणि प्रथमान्यासन्ना तेहनागं महिमानः सचन्द्र यत्र भूर्भेषाद्याः सन्ति देवाः। मन्त्रपुष्पाञ्जलिं समर्पयामि। तदुपरान्ते प्रदक्षिणां यानि कानि च पापानि जन्म जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु। प्रदीक्षाणां पदे पदे प्रदक्षिणां समर्पयामि। तदुपरान्ते हस्ते अक्षतपुष्पाणि गृहीत्वा प्रार्थयेत याशेष्वयं जगदनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धेः श्रद्धां सदां कुलजनप्रभवस्य लज्जां तां त्वां नताश्म परिपालयते। देवि विश्वं विद्युद्दाम समप्रभां मृगपरिस्कन्दस्थितां भेषणां कन्याभिकरवालखेटविलसद्धस्ताभिरासेवितां हस्तैश्चक्रगदाशिखेटविशिखां चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शयधरां दुर्गां त्रिनेत्रां भजे। श्रीलक्ष्मी धृते मेधा स्वाहा प्रज्ञा सरस्वती माङ्गल्येषु प्रभुज्यन्ते सप्तैता घृतमातृकाः। या देवी सर्वभूतेषु कालीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु महालक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु महासरस्वतीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। बालार्कमण्डलाभाषां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशमराभीतिर्धारयन्तीं शिवां भजे। दीपज्योति परब्रह्मा दीपज्योति जनार्दना दीपो मे हरतु पापं दीपज्योति नमोऽस्तु ते। प्रार्थनापूर्वकं नमस्कारकान् समर्पयामि। अक्षतपुष्पाणि समर्पयामि। हस्ते जलमादाय बोलिएगा अनेन पूजनेन पूजित देव्यै प्रियन्तान्नमः। बोले षोडश मातृकाओं की जय। बोले श्री सहिता सप्तघृत मातृकाओं की जय। बोले त्रिगुणात्म देवी श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्म देवियों की जय। हस्ते अक्षत पुष्पाणि गृहीत्वा अथ ग्रहाणां ध्यानम्। ॐ कृष्णेन रजसा प्रतमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्। आदित्यादि नवग्रह मंडल देवता अधिदेवता प्रत्यय देवता सहित गणेशादि पंचलोकपाल इंद्रियादि 10 दिक्पाल देवताभ्यो नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। नमस्कारकान् समर्पयामि। अथ श्री क्षेत्रपाल देवता ध्यानम्। नाहिष्पाशा मा वेदान्यस्माद् वैश्वानरात् पुरा एतारमग्नेः एमेन वृतम् अमर्त्यं वैश्वं नरं क्षेत्रच्या यदेवः। अजरादि क्षेत्रपाल देवताभ्यो नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। नमस्कारकान् समर्पयामि। श्री हनुमत देवता ध्यानम्। हस्ते अक्षतपुष्पाणि गृहीत्वा हस्ते तुलसीदलं गृहीत्वा मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीरामदूतं शरणं प्रपद्ये। ॐ हं हनुमते नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। नमस्कारकान् समर्पयामि। अथ श्रीरामचन्द्र देवता ध्यानम्। ॐ ध्यायेदाजानुबाहुं घृतशरधनुषं पद्मपद्मासनस्थं वीतं वासोवसानां नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढशीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदित्तं नरतमुरुजटाशेखरं चन्द्रमण्डलं रामचन्द्रं। श्री सीतारामचन्द्रदेवताभ्यो नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि सकुण्डले दण्डपाणि स्तनतिमिरनीला व्यालयज्ञोपवीति कृतसमयसपर्या विघ्नविच्छेदहेतुर्जयति वटुकनाथः सिद्धितः साधकानां। श्रीकालभैरवदेवताभ्यो नमः। क्षेत्रपालदेवताभ्यो नमः। द्वारपाल देवताभ्यो नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। नमस्कारकान् समर्पयामि। अथ पूजन प्रारम्भः। आसनार्थे पुष्पाणि गृहीत्वा पुष्पाणि समर्पयामि। आसन के लिए एक पुष्प दे देंगे। जल। ॐ मा देवस्य द्वासविदुः प्रसवेश्विनोर्बाहुभ्यां भूष्णो हस्ताभ्यां मा पाद्योः पाद्यं हस्तयोः अर्घ्यं मुखे आचमनीयं स्नानमाचमन्यं सर्वाङ्गेषु स्नानं जलं समर्पयामि। तदपरान्ते पञ्चामृतस्नानं पञ्चनद्यः सरस्वतीमपि अन्ते स्रोतसः सरस्वतीर्पञ्चदाशो देशे भवत्सरिता। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धजलगङ्गाजलस्नानं समर्पयामि। तदपरान्ते गन्धोदकस्नानं गन्धद्वा पारां दुरादर्शां नित्यपुष्टां करेशनीम् ईश्वरीं सर्वभूतानां तामिहोपवेश्यं गन्धोदकस्नानं समर्पयामि। तदुपरान्ते वस्त्रम् उपवस्त्रं रक्षासूत्रम् उपास्मै गायतान्नरः पवमाना इन्दवे अभिदेवां इयक्षते। वस्त्रम् उपवस्त्रं रक्षासूत्रं समर्पयामि। वस्त्रान्ते आत्मनीयं जलं समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सहजं पुरस्तात् आयुष्यमग्रं शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आत्मनीयं जलं समर्पयामि। तदुपरान्ते चन्दनानिलेपनं त्वां गन्धर्वागणौ स्वामीन्द्रस्त्वां बृहस्पतिः त्वामोगदेशो मो राजा विद्वान् क्ष्मादमुच्यता। चन्दनानुलेपनं समर्पयामि। तदुपरान्ते अक्षद्पुष्पाणि दुर्वाङ्कुराञ्च अक्षराश्च सुरश्रेष्ठ कुङ्कुमाक्ताशोभिता मया निवेदिता भक्त्या गृहाणा परमेश्वरा माल्यादेन सुगन्धेन मालित्यादिनिवय प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। दुर्वाङ्कुराणि संयमितान् मङ्गलप्रदानानि तास्तव पूजार्थं गृहाणा गणनायका। अक्षद्पुष्पाणि दुर्वाङ्कुरान् समर्पयामि। शमिपत्रं जतो यतः शमीह चेततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः। शमिपत्रं समर्पयामि। तदुपरान्ते बिल्वपत्रं त्रिदलं त्रिगुणाकारं त्रिनेत्रं चादिधायधं त्रिजन्मपावसंहारं बिल्वपत्रं शिवार्पणं बिल्वपत्रं समर्पयामि। तदुपरान्ते नानापरिमलद्रव्याणि अहिरिव भोगैः पर्चेति बाहुं जायाहेतिं परिबाधमानास्तग्नो विश्वावयुनानि विद्वान् पुमान् पुमाग्गो सम्परिपाद विश्वतः नानापरिमलद्रव्याणि समर्पयामि। तदुपरान्ते सुगन्धित इत्रं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् सुगन्धित्रमित्रफुल्लेलं समर्पयामि। तदुपरान्ते नैवेद्यं पुरतो निधाय धूपं वनस्पतिसोद्भूतं गण्ढाद्यगण्ढोत्तमः आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां साज्यं च संयुक्तं मन्यना योजितं मया दीपं गृहाण देवेश त्रैलोक्यातिमिरापहं प्रत्यक्षधूपं दीपं दर्शयामि। धूपदीपान्ते आचमनीयं जलं समर्पयामि। हस्तौ प्रक्षाल्य गोविन्दाय नमो नमः। नैवेद्यस्पर्शनं कुर्यात्। त्वदीयमस्तु गोविन्द तुभ्यमेव समर्पये। गृहाण सुमुखो भूत्वा प्रसीद परमेश्वर। नैवेद्यं निवेदयामि। नैवेद्यान्ते पञ्च आत्मन्यं जलं समर्पयामि। प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मद्यपानमुद्रापोषणं हस्तप्रक्षालनं मुखप्रक्षालनमिति आत्मन्यं जलं समर्पयामि। तदुपरान्ते अखण्डितफलम् इदं फलं मया देवं स्थापितं पुरुषस्तव तेन मे शमलरवाप्ति भवेज्जन्मनि जन्मनि। अखण्डितफलं समर्पयामि। तदुपरान्ते आत्मनीयं जलं समर्पयामि। तदुपरान्ते करोद्वर्तनं चन्दनानुलेपनं सिञ्चन्ति परिखिञ्चन्त्यत्सिञ्चन्ति पुनन्ति चाशुरा ये बभ्रे मदे किन्द्वो पदति किन्द्वः। करोद्वर्तनं चन्दनानुलेपनं समर्पयामि। तदुपरान्ते द्रव्यदक्षिणां यद्दत्तं यत्परादानं यत्पूर्तं जाशदक्षिणाः तरग्निर्वैश्वकर्मणस्वर्देवे गुणोदहता द्रव्यदक्षिणां समर्पयामि। सर्वोपरि आत्मनीयं जलं समर्पयामि। तदुपरान्ते कपूरार्तिक्यम् ॐ मायिदग्गो हवे प्रजननं मे अस्तु दशवीरग्गो सर्वगणग्गुस्वस्ताये आत्मशानि पराजाशानि वजोशानि लोकशन्यभयशानि अग्निः प्रजां बाहुलां मे करोत्पन्नं वयोरेतो अस्मासु दत्ता। कपूरार्तिक्यं समर्पयामि। सर्वोपरि आचमनीयं जलं समर्पयामि। हस्तौ प्रक्षाल्य गोविन्दाय नमो नमः। मंत्रपुष्पांजलि ओम यज्ञेन यज्ञमय जन्तदेवास्ताय धर्माणि प्रथमान्याशन्नादेहनागं महिमानः सचन्द्र यत्र पूर्वेषाद्याः सन्ति देवाः। मंत्रपुष्पांजलिं समर्पयामि। नमस्कारकान् समर्पयामि। तदुपरान्ते प्रदक्षिणां यानि कानि च पापानि जन्म जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु। प्रदीक्षाणां पदे पदे प्रदक्षिणां समर्पयामि। तदुपरान्ते हस्ते अक्षतपुष्पाणि गृहीत्वा प्रार्थयेत। ॐ यं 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 यक्षरूपं दशदशवदनं भूमिकम्पायमानं सं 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 सहारमूर्ति शिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीप्तकायां मृगतन्मुखं चोर्ध्वरेकाकपालं बं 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 प्राणनाशां प्रणतपशुपतिं क्षेत्रपालं नमामि। अतुलितबलधामं हेमशैलावदेहं धनजन्मकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामदेशं रघुपतिप्रियभक्तं मातदातं नमामि। राम रामेति रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं श्रीराम नाम वरानने। श्रीराम राम वराणे तीक्ष्णदौष्ट्र महाकाय कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यम् अनुज्ञां दातुमर्हसि। सूर्य हरे तम कष्ट करे कम चंद्र बड़े मुद मंगलकारी। सूर्य हरे तम कष्ट करे कम चंद्र बड़े मुद मंगलकारी। बुद्धि पवित्र करे बुध नित्य बढ़ावत ज्ञान गुरु अधिकारी। शुचि जीवन शुक्र सदैव करे। शुचि जीवन शुक्र सदैव करे। शशि शोक हरे रवि दृष्टि निहारी। राहु रहे गति केतु करे मति। दिव्यानुग्रह शोहित भारी। दिव्यानुग्रह शोहित भारी। प्रार्थना पूर्वकं नमस्कारकान् समर्पयामि। अक्षत पुष्पाणि समर्पयामि। हस्ते जलमादाय बोलेगा अनेन पूजनेन पूजित देवताः प्रियंतान्न मम। बोले आदित्यादि नवग्रह मंडल देवताओं की जय। बोले प्रेम से बोलिए सीता रामचंद्र भगवान की जय। पृथ्वी उपरि स्वास्तिक निर्माणं कुर्यात्। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। अथ पृथ्वीदेवी ध्यानम्। ओम मामहेद्योः पृथिवी च न इमं जन्यं मिमिक्षतां मा पिप्रदान्नो भरेमभिः। श्री पृथ्वीदेव्यै नमः। श्री वसुंधरायै नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। नमस्कारकान् समर्पयामि। तदपरान्ते हस्ते अक्षतपुष्पाणि गृहीत्वा ब्रह्मादि सर्वतो भद्रमण्डल देवता ध्यानम्। ओम ब्रह्मज्ञानं प्रथमं पुरस्ताद्विषेमतः सुरुचोपेन आवह सपुण्या उपमा अस्य पिष्ठाः सदश्च योनिम सदश्च विवह। ओम ब्रह्मादि सर्वतो भद्रमण्डल देवताभ्यो नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। कहा था तिला तो करो, पीला चावल फूल तो रख करके ब्रह्म सर्वतोभद्र पर चढ़ाओ। सर्वतोभद्र हस्ते अक्षत पुष्पाणि गृहीत्वा अथ श्री व्यासनारायण देवता सहित शुक नारद धुंधकारी देवता ध्यानम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिदये वासिष्ठाय नमो नमः। नन्दकारी यथा वञ्चे सप्तग्रन्थसमायुधे उषेत्वाक्षि प्रभूपेत्वा भगवतामृतं तदाहं देवमुक्तास्यां सप्ताश्रवणेन वै अनुकम्पय मां नाथ प्रसीद परमेश्वर। शेषुकरूपप्रबोधज्ञ सर्वशास्त्र विशारदा एतत्कथा प्रकाशेन मदज्ञानं विनाशय संसारसागरे मग्नं दीनं मा करुणानिधे कर्मग्राहा गृहीताङ्गं मामोद्धर भवार्णवात्। श्रीव्यासनारायणाय नमः। श्रीशुकदेवताभ्यो नमः। धुन्धकारी देवता सहित नारद देवताभ्यो नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। नमस्कारकान् समर्पयामि। हस्ते अक्षतपुष्पाणि गृहीत्वा हस्ते तुलसीदलं गृहीत्वा अथ श्री लक्ष्मीनारायण देवता ध्यानम्। कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नाशाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं। सर्वांगे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिं गोपालचूडामणिं। श्री लक्ष्मी नारायण देवताभ्यो नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। अथ भगवते श्री शाम सदाशिव देवता ध्यानम्। ॐ मा नमः शम्भवाय च मयो भवाय च नमः, शङ्कराय च मयस्कराय च नमः, शिवाय च शिवतराय च। सर्वगण सर्व सपरिवार श्री उमामहेश्वर देवताभ्यो नमः। ध्यानं ध्यानार्थे अक्षतपुष्पाणि समर्पयामि, नमस्कारकान् समर्पयामि। अथ पूजन प्रारंभः। आसनार्थे पुष्पम समर्पयामि। सामने फूल चढ़ा दीजिए। आसनार्थे पुष्पाणि समर्पयामि, तदुपरान्ते जलम्। ॐ मा देवसिद्वा सविदुः प्रशवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां मा पाद्योः पाद्यं हस्तयोः अर्घ्यं मुखे आचमनीयं स्नानमाचमन्यं जलं समर्पयामि। तदुपरान्ते पञ्चामृतस्नानं पञ्चनद्यः सरस्वतीमपि यन्ते स्रोतसः सरस्वती पञ्चदाशो देशे भवत्सरिता। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धजलस्नानं गङ्गाजलस्नानं समर्पयामि। तदुपरान्ते गन्धोदकस्नानमहिरिव भोगैः पर्जयद्बाहुं जायाहेतिं परिबाधमानः हस्तघ्नो विश्वावयोनानिद्वान् पुमान् पुमागो सम्परिबाध विश्वतः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते शुद्धजलस्नानं समर्पयामि। तदुपरान्ते वस्त्रम् उपवस्त्रं रक्षासूत्रम् उपास्मै गायतान्नरः पवमाना एन्दवे अभिदेवां इयक्षते। वस्त्रम् उपवस्त्रं रक्षासूत्रं समर्पयामि। वस्त्रान्ते आचमनीयं जलं समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सहजं पुरस्तात् आयुष्यमग्रं शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। चन्दनानुलेपनं गन्धद्वारां दरादर्शां नित्यपुष्टां करेशनीमीश्वरीं सर्वभूतानां तामिहोपवेश्यं चन्दनानुलेपनं समर्पयामि। तदुपरान्ते अक्षतपुष्पाणि दुर्वाङ्कुराञ्च अक्षताश्च सुरश्रेष्ठ कुङ्कुमाक्ता शोभिता मया निवेदिता भक्त्या गृहाणा परमेश्वरा माल्यादेन सुगन्धेन मालित्यादिनिपय प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यतां दुर्वाङ्कुरान् संयतान् मङ्गलप्रदान् आनितास्तव पूजार्थं गृहाणा गणनायका जतो यतः समीहसे ततो नो अभयं गुरो षण्णः गुरुप्रजाभ्यो भयन्नः पशुभ्यः। तुलसी हेमरूपां च रत्नरूपां च मञ्जरीं भवमोक्षप्रदां तुभ्य समर्पयामि। हरिप्रियामक्षतपुष्पाणि दुर्वाङ्कुरान् समर्पयामि। शमीपत्रं तुलसीदल तुलसी मञ्जरीं च समर्पयामि। बिल्वपत्रं त्रिजलं त्रिगुणाकारं त्रिनेत्रं च दिधाय धन्द्रे जन्मपापसंहारं बिल्वपत्रं शिवार्पणम्। तदुपरान्ते नानापरिमलद्रव्याणि ॐ महिरिव भोगैः वर्जैर्बाहुं जायाहेतिं परिबाधमानः हस्तघ्नो विश्वावयोनानि विद्वान् पुमान् पुमागो सम्परिबाध विश्वतः। नानापरिमलद्रव्याणि समर्पयामि। तदुपरान्ते सुगन्धित इत्रमित्रफुल्लेलं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् सुगन्धित इत्रमित्रफुल्लेलं समर्पयामि। तदुपरान्ते नैवेद्यं पुरतो निधाय धूपम् वनस्पसोद्बोधं गण्डादौ गण्डोत्तमाग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां साज्यं च मन्यसंयुक्तं मन्निना योजितं मया देवं गृहाण देवेश त्रैलोक्यातिमिरापः। प्रत्यक्षधूपं दीपं दर्शयामि। दीपान्ते आत्मनीयं जलं समर्पयामि। हस्तौ प्रक्षाल्य गोविन्दाय नमो नमः। नैवेद्य। नैवेद्यम् ॐ मा त्वदीयं वस्तु गोविन्दादभ्यमेव समर्पये गृहाण सुमुखो भूत्वा प्रसीदा परमेश्वर नैवेद्यं निवेदयामि सफलताम्बुलपेटिकायां समर्पयामि सर्वोपरि पञ्च आचमन्यं जलं समर्पयामि प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पान्यम् उत्तरापोषणं हस्तप्रक्षालनं मुखप्रक्षालनम् इति आचमन्यं जलं समर्पयामि। तदुपरान्ते अखण्डर्धफलम् इदं फलं मया देवं स्थापितं पुरुषस्तव तेन मे सफलरवाप्ति भवेत् जन्मनि जन्मनि। अखण्डऋतफलं समर्पयामि। ऋतफलान्ते आत्मनीयं जलं समर्पयामि। तदुपरान्ते करोत्वर्तनं चन्दनानुलेपनं सिञ्चन्ति परिखिञ्चन्त्युत्सिञ्चन्ति पुनन्ति च शुरायेव प्रेमदे किन्त्वोपरदिकिन्त्वः। करोत्वर्तनं चन्दनानुलेपनं समर्पयामि। तदुपरान्ते द्रव्यदक्षिणां यद्दत्तं यत्परादानं यत्पूर्तं जाशदक्षिणाः तदग्निर्वैश्वकर्मणस्वर्धे वेखुनो दधता द्रव्यदक्षिणां समर्पयामि। सर्वोपरि आचमनीयं जलं समर्पयामि। कपूरार्तिक्यं मारात्रिपार्थिर्वग्गो रजः पितृप्रायधामभिः दिवः सदा गुसि बृहति विशसात्वेकं वर्तते तमः। कपूरार्तिक्यं समर्पयामि। सर्वोपरि आचमनीयं जलं समर्पयामि। हस्तौ प्रक्षाल्य गोविन्दाय नमो नमः। तदुपरान्ते मन्त्रपुष्पाञ्जलि यत्नेन यत्नमय जन्तदेवास्तानि धर्माणि प्रथमान्याशन्ना देहनागं महिमानः स्वचन्द्र यत्र पूर्वेषाद्याः सन्ति देवाः। मन्त्रपुष्पाञ्जलिं समर्पयामि। तदुपरान्ते प्रदक्षिणां यानि कानि च पापानि जन्म जन्मान्तर्गतानि च तानि सर्वाणि नश्यन्तु प्रदीक्षाणां पदे पदे। प्रदक्षिणां समर्पयामि। तदुपरान्ते हस्ते अक्षतपुष्पाणि गृहीत्वा प्रार्थयेत। शिवना पृथिविनो भवान् रक्षरा निवेशनीच्छानः शर्म सुप्रधाः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तन्वन्ति देव्यैस्तवैर्वेदैशाङ्गपदक्रममर्षदैर्गायन्ति यं शामगाः ध्यानावस्थगतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। ॐ व्यासाय विष्णुरूपाय व्यासरूपाय जिष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षोरबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। हाथ में चक्र रहे जिनके यारो शेष की शैया विराज रहे हैं। हाथ में चक्र रहे जिनके यारो शेष की शैया विराज रहे हैं। भक्तों का मान सदा रखते निज भक्त का भाव निहार रहे हैं। निज भक्त का भाव निहार रहे हैं। ध्यान करे जो सदा इनका, ध्यान करे जो सदा इनका, उनकी मनसा को सवार रहे हैं। हे शालिग्राम हे विष्णु चतुर्भुज आपको भक्त पुकार रहे हैं। आपको भक्त पुकार रहे हैं। प्रार्थना पूर्वकं नमस्कारकान् समर्पयामि। अक्षत पुष्पाणि समर्पयामि। हस्ते जलमादाय बोलेगा अनेन पूजनेन पूजित देवताः प्रियन्तान्न मम। हस्ते अक्षतपुष्पाणि गृहीत्वा बिल्वपत्रं गृहीत्वा अथ भगवते श्रीशाम सदाशिव प्रार्थना। ॐ अशितगिरिशमं। हाथ में सफेद चावल फूल दुबी बेल पत्र रख करके भगवान शिव जी की क्षमा प्रार्थना करेंगे। अशित गिरिशमं स्यात् कज्जलं सिन्धु पात्रे शुरतरवर शाखा लेखनी पत्रमूर्वी लिखित यदि गृहीत्वा शारदा सर्वकालं। तदपि तव गुणानामेष पारं नयाति। वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाशयं च वरदं वन्दे शिवं शङ्करम् वन्दे शिवं शङ्करं। भगवते श्री श्याम सदाशिवाय नमः। प्रार्थना पूर्वकं नमस्कारकान् समर्पयामि। अक्षत पुष्पाणि समर्पयामि। बोले यज्ञनारायण भगवान की जय। बोले श्याम सदाशिव जी महाराज की जय। हस्ते अक्षत पुष्पाणि गृहीत्वा अथ पितृदेवता ध्यानम्। ॐ मा पितृभ्यः स्वधाभ्यः स्वधा नमः पितामहेभ्यः स्वधाभ्यः स्वधा नमः। क्षन्वितरो मे मदन्तपितरो द्रिबन्धपितरः पितरः शुन्धध्वं मा। कश्यप गोत्र गर्ग गोत्र भारद्वाज गोत्र विराट गोत्र समस्त पितृदेवताभ्यो नमः। ध्यानं ध्यानार्थे तिलाक्षत समर्पयामि। नमस्कारकान् समर्पयामि। जल जल छिड़क दो, चंदन लगा दो। देवस्य त्वा सविदुः प्रशवेश्विनोर्बाहुभ्यां भूष्णो हस्ताभ्यां पाद्योः पाद्यं हस्तयोः अर्घ्यं मुखे आचमनीयं स्नानमाचमन्यं जलं समर्पयामि। तत्परान्ते चन्दनानुलेपनं त्वां गन्धर्वा अघनोस्त्वामीन्द्रस्त्वां बृहस्पतिः त्वामोखदेशोमो राजा विद्वान् लक्ष्मादमुच्यता। चन्दनानुलेपनं समर्पयामि। तत्परान्ते अक्षत पुष्पाणि पीले चावल फूल पे चढ़ा दीजिए। अक्षदाशा सरश्रेष्ठ कुमकुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाणा परमेश्वरा। माल्यादेन सुगन्धेन मालित्यादि वै प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। अक्षत पुष्पाणि समर्पयामि। दीपक दिखा के आइए। प्रत्यक्ष धूपं दीपं नैवेद्यम्। ॐ चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्रात् वायुश्च प्राणश्च मुखादग्निरजायत। प्रत्यक्षधूपं दीपं दर्शयामि। दीपान्ते आचमनीयं जलं समर्पयामि। नैवेद्यं निवेदयामि। नैवेद्यान्ते पंच आचमनीयं जलं समर्पयामि। 5 बार जल घुमा दीजिए। प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पाणिमुत्तरापोषणं हस्तप्रक्षालनं मुखप्रक्षालनम् इति आचमनीयं जलं समर्पयामि। प्रार्थयेत। तिल जाओ चावल रख करके क्षमा प्रार्थना। ॐ मा नमो वः पितरो रसाय नमो वः पितरः शोकाय नमो वः पितरो जीवाय नमो वः पितरः स्वधायै नमो वः पितरो घोराय नमो वः पितरो जीवमन्यवे नमो वः पितरः पितरो नमो वो गृहान्नः पितरो दत्तसदो वः पितरो देख्मै तद्वः पितरो पास आधत्त पितरो। समस्त पितृदेवताभ्यो नमः। ध्यानं ध्यानार्थे नमस्कारकान् समर्पयामि। प्रार्थनापूर्वकं नमस्कारकान् समर्पयामि। अक्षत पुष्पाणि समर्पयामि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे। आवाहनं न जानामि न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वर। बोले वीर बजरंगबली महाराज की जय। बोले भागवत महापुराण की जय। हस्ते जलमादाय अनेन पूजनेन पूजित देवताः प्रियन्तान् मम। गर्ग गोत्र, भारद्वाज गोत्र, कश्यप गोत्र, विराट गोत्र समस्त पितृदेवताभ्यो नमः। बोले लक्ष्मी नारायण भगवान की जय। अथ ब्राह्मण पूजनम्। मुख्य यजमान शीघ्रातिशीघ्र यज्ञ मंडप में श्री भगवान शिव जी के प्रांगण में पधारेंगे। आज की प्रातःकालीन आरती कुछ क्षणों पश्चात प्रारंभ होने वाली है। जिन जिन भक्तजनों को आज की प्रातःकालीन मंगलमयी आरती में सम्मिलित होना हो वह यज्ञ मंडप में आकर के अपने जीवन को कृतार्थ बनाएंगे, भगवान की मंत्र पुष्पांजलि करेंगे, आरती करेंगे। बोले लक्ष्मी नारायण भगवान की जय। रविरुद्र पितामह विष्णुनुतं हरिचन्दन कुङ्कुमपङ्कयुतं मुनिवेन्द्र गणेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम् तव नौमि सरस्वती पादयुगम्। शशिशुद्धाशुधाहिमदाम्रयुतं शरदाम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम् तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभीतिनुतं भवभावविभावितभिन्नपदं प्रभुचित्तसमाहित साधुपदं तव नौमि सरस्वती पादयुगम् तव नौमि सरस्वती पादयुगम्। भवसागरमञ्जनभीतिनुतं। प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयोगं तव नौमि सरस्वती पादयोगम्। विप्रप्रसादाद्धरणीधरोऽहं विप्रप्रसादात् कमलावरोऽहं विप्रप्रसादात् अजिताजितोऽहं विप्रप्रसादात् मम राम नाम विप्रप्रसादात् मम राम नाम। बोले विप्रनारायण भगवान की जय। आरती की तरफ अग्रसर होंगे। बोले लक्ष्मी नारायण भगवान की जय। हरे कर दीपक बजावे शंख सुरपति गणपति के झांझ भैरव झालर झरत है षड्मुख रटत सहस्त्र नाम कृष्ण कृष्ण ऐसे नंद गोपाला की आरती करत है ऐसे नंद लाला की आरती करत है। ओम जय जगदीश हरे स्वामी जय जगदीश हरे भक्त जनों के संकट दास जनों के संकट क्षण में दूर करे। ओम जय जगदीश हरे जो ध्यावे फल पावे दुख बिना से मन का स्वामी दुख बिना से मन का सुख संपत्ति घर आवे सुख संपत्ति घर आवे कष्ट मिटे तन का। ओम जय जगदीश हरे मात पिता तुम मेरे शरण गाहूँ मैं किसकी स्वामी शरण पढ़ूँ मैं किसकी तुम बिन दूजा। आस करूँ मैं जिसकी ओम जय जगदीश हरे। तुम पूर्ण परमात्मा तुम अंतर्यामी स्वामी तुम अंतर्यामी। पार ब्रह्म परमेश्वर पार ब्रह्म जगदीश्वर तुम सबके स्वामी ओम जय जगदीश हरे। तुम करुणा के सागर तुम पालन करता स्वामी तुम पालन करता। मैं मूरख खल कामी मैं सेवक तुम स्वामी कृपा करो भरता ओम जय जगदीश हरे। तुम हो एक अगोचर सबके प्राणपति स्वामी सबके प्राणपति। किस विधि मिलाहूँ दया मैं किस विधि मिलाहूँ कृपा मैं तुमको मैं कुमति ओम जय जगदीश हरे। दीन बंधु दुख हरता तुम रक्षक मेरे स्वामी तुम रक्षक मेरे। करुणा हस्त बढ़ाओ अपने हाथ उठाओ द्वार पड़ा तेरे ओम जय जगदीश हरे। विषय विकार मिटाओ पाप हरो देवा स्वामी पाप हरो देवा। श्रद्धा भक्ति बढ़ाओ श्रद्धा प्रेम जगाओ संतन की सेवा ओम जय जगदीश हरे। तन मन धन सब है तेरा स्वामी सब कुछ है तेरा। तेरा तुझको अर्पण तेरा तुझको समर्पण क्या लागे मेरा ओम जय जगदीश हरे। श्याम सुंदर जी की आरती जो कोई नर गावे स्वामी प्रेम सहित गावे। कहत शिवानंद स्वामी मन भजत हरि हर स्वामी मन वांछित फल पावे ओम जय जगदीश हरे। जय जगदीश हरे स्वामी जय दीनानाथ हरे स्वामी जय बद्रीनाथ हरे। भक्त जनों के संकट दास जनों के संकट क्षण में दूर करे ओम जय जगदीश हरे स्वामी जय जगदीश हरे प्रभु जय जगदीश हरे। बोले विष्णु भगवान की जय। काल की विकराल की त्रिलोकेश्वर त्रिकाल की, काल काल की, भोले शिव कृपाल की। करो रे मंगल आरती मृत्युंजय भगवान की। करो रे मंगल आरती मृत्युंजय भगवान की। बाबा महाकाल की हो मेरे महाकाल की। बाबा महाकाल की हो मेरे महाकाल की। उज्जैनी सरकार की। करो रे मंगल आरती मृत्युंजय भगवान की। करो रे मंगल आरती मृत्युंजय भगवान की। पीत पुष्प बाघांबर धारे नंदे तेरे सवारे, हा नंदे तेरे सवारे। पीत पुष्प बाघांबर धारी नंदी तेरी सवारी, हा नंदे तेरी सवारी। त्रिपुंडधारी है त्रिपुरारी भोले भव भयहारी, हा भोले भव भयहारी। त्रिपुंडधारी है त्रिपुरारी भोले भव भयहारी, हा भोले भव भयहारी। शंभो दीन दयाल की तीन लोक दिगपाल की। शंभो दीन दयाल की तीन लोक दिगपाल की। कैलाशी शशिभाल की। करो रे मंगल आरती मृत्युंजय भगवान की। करो रे मंगल आरती मृत्युंजय भगवान की। बाबा महाकाल की हो मेरे महाकाल की। बाबा महाकाल की हो मेरे महाकाल की। उज्जैनी सरकार की। करो रे मंगल आरती मृत्युंजय भगवान की। करो रे मंगल आरती मृत्युंजय भगवान की। डमरू बाजे डम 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 नाचे शंकर भोला, हा नाचे शंकर भोला। डमरू बाजे डम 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 नाचे शंकर भोला, हा नाचे शंकर भोला। बम भोले शिव बम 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 चढ़ा भांग का गोला, चढ़ा भांग का गोला। बम भोले शिव बम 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 चढ़ा भांग का गोला, चढ़ा भांग का गोला। जय जय हृदय विशाल की आशुतोष प्रतिपाल की। जय जय हृदय विशाल की आशुतोष प्रतिपाल की। नवनाधक धक ज्वाल की। करो रे मंगल आरती मृत्युंजय भगवान की। करो रे मंगल आरती मृत्युंजय भगवान की। आरत हारे पालन हारे तू है मंगलकारी, हाँ तू है मंगलकारी। आरत हारी पालन हारी तू है मंगलकारी, हाँ तू है मंगलकारी। मंगल आरती करे नर नारी पाय पदार्थ चारे, हाँ पाय पदार्थ चारे। मंगल आरती करे नर नारी पाय पदार्थ चारे, पाय पदार्थ चारे। काल रूप महाकाल की कृपा सिंधु भगवान की। काल रूप महाकाल की कृपा सिंधु भगवान की। उज्जैनी सरकार की। करो रे मंगल आरती मृत्युंजय भगवान की। करो रे मंगल आरती मृत्युंजय भगवान की। करो रे मंगल आरती मृत्युंजय भगवान की। काल के विकराल की त्रिलोकेश्वर त्रिकाल की। काल की विकराल की त्रिलोकेश्वर त्रिकाल की। शंभो शिव कृपाल की करो रे मंगल आरती। मृत्युंजय भगवान की करो रे मंगल आरती। मृत्युंजय भगवान की। बाबा महाकाल की हो मेरे महाकाल की। बाबा महाकाल की हो मेरे महाकाल की। उज्जैनी सरकार की करो रे मंगल आरती। मृत्युंजय भगवान की करो रे मंगल आरती। मृत्युंजय भगवान की करो रे मंगल आरती। मृत्युंजय भगवान की। बोले मृत्युंजय महादेव की जय। कर्पूर गौरम करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव। पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां पार्वतीनाथ सर्वपापहरो भव सर्वपापहरो भव। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। गोविन्दाय नमो नमः। अपने अपने स्थान पे परिक्रमा कर लेंगे। यानि कानि च पापानि जन्म जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तो प्रतीक्षाणां पदे पदे। जलेन शीतलीकरणं पुष्पैः देवता अभिवन्दनं हस्ताभ्यामात्माभिवन्दनं परमात्माभिवन्दनम् आरोग्यार्थे आरार्तिग्रहणम्। भगवान को आरती दिखा दीजिए। शुभं भवति कल्याणम् आरोग्यं सुखसम्पदम् आत्मतत्त्व प्रबोधाय दीपज्योति नमोस्तुते। दीपज्योति परब्रह्म दीपज्योति जनार्दना दीपो मे हरतु पापं दीपज्योति नमोस्तुते। दीपज्योति नमोस्तुते। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। हस्ते अक्षतपुष्पाणि गृहीत्वा अथ मंत्रपुष्पांजलिः। सभी भक्तगण हाथ जोड़ करके बड़े ही भाव के साथ में भगवान श्री बांके बिहारी लाल की मंत्र पुष्पांजलि करेंगे। ओम यज्ञेन यज्ञमय जन्त देवास्तानि धर्माणि प्रथमान्यासन्ना ते हनाकं महिमानः सचन्द्र यत्र भूर्पे शाद्याः सन्ति देवाः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। ॐ तद्वशाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ कात्यायन्यै च विद्महे कन्याकुमारै च धीमहि तन्नो दुर्गे प्रचोदयात्। सुमन सुगंधित पुष्पले। सुमन सुभक्ति सुजान पुष्पांजलि अर्पण करूं स्वीकारिये सरकार स्वीकारिये सरकार। नाना सुगंधि पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिरमया दत्ता गृहाण परमेश्वर। देवदेवोत्तम देवता पुराण पुरुषोत्तम देवताभ्यो नमः। मंत्र पुष्पाञ्जलिं समर्पयामि। नमस्कारकान् समर्पयामि। अपने स्थान से प्रणाम कर लेंगे। नमः नमः सर्वहितार्थाय जगदाधार हेतवे पाञ्चोऽयं प्रणामस्ते प्रयत्नेन मया कृतः। जलसिंचनम्। ॐ मा द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि। बोले गजानन स्वामी की जय। बोले वीर बजरंग बली महाराज की जय। बोले बांके बिहारी लाल की जय। बोले राधा रानी सरकार की जय। बोले भक्त वत्सल भगवान की जय। बोले भक्त और भगवान की जय। बोले भक्त और देवी की जय। बोले अपने माता पिता की जय। बोले अपने गुरु गोविंद की जय। बोले प्रातः कालीन आरती की जय। बोले व्यास नारायण भगवान की जय। बोले श्रीमद् भागवत महापुराण की जय। बोले सत्य सनातन धर्म की जय। धर्म की जय हो। धर्म की जय हो। अधर्म का नाश हो। अधर्म का नाश हो। प्राणियों में सद्भावना हो। प्राणियों में सद्भावना हो। विश्व का कल्याण हो। विश्व का कल्याण हो। गौ मातु की जय हो। गौ मातु की जय हो। ओम नमः पार्वती पतये हर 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 महादेव शंभो। बोले काल हर काल हर कष्ट हर कष्ट हर दुख हर दुख हर दारिद्र्य हर दारिद्र्य हर सर्व विपत्ति हर सर्व विपत्ति हर रिद्धि सिद्धि कर रिद्धि सिद्धि कर हर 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 महादेव शंभो। बोले अन्नपूर्णा विशालाक्षी सहित काशी विश्वेश्वर भगवान की जय। जय जय श्री राधे। जय जय।